che Bye. गुरुत्वं विस्तारं क्षितिधरपति पार्वती च नितम् वा आचिद्य त्वयि करणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमती नितं वा प्राग्भारः स्थगयति लघुत्वम् नयति च कनकदली काण्डवडली उभाभ्यां ऊरुभ्याम् उभयमविनिर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणदि कठिनाभ्याम् गिरिसुदे विधित्ये जानुभ्याम् विभुदकरि कुम्भद्वयमसि परा विगुणशर गर्भो गिरिसुदे निशङ्गो जङ्केते विषमविशिको बाडमकृत यदग्रे दृश्यन्ते दश शरबलाः पादयुगणे नकाग्रच्चात्मानः सुरमकुडशनकै निशिता श्रुति ददधि तवयौ शेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोपाद्यं पादः पशुपतिजडाचूडदडिः ययोलाक्षालक्ष्मी अरुणकरिचूडामणि रुचिः नमो वाकम्ब्रू नयनरमणीयाय पदयो तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवदे असूयत्य कमले ताडयति ते चिरादन्तः शल्यम् दहन हृदमुन्मूलितवता तुलाकोढी कोणै किलिकिलिदमीशा हन्तव्यम् हिमगिरिनिवासैकचतुरौ निशायाम् निद्राणा निशि चरमभावे च विशदौ वरं लक्ष्मीपात्रम् श्रियमतिसृजन्तौ समयिना। सरोजं त्वत्पादौ जननि जयतिश्च त्रमिह किं पदं ते कीर्तिना प्रपदमपदम् देवि विपदा नीतं कथं नीतं सद्भिः कटिनकमटीकर्पौरतुला कथं बाबाहुभ्या उभयमनकाले पुरभिदा यदा दायन्यस्तं दृशविदयमानेन मनसा न गैर्काला स्त्रीणाम् करकमलसङ्कोच दिव्यानां हसदैव ते चण्डिचरणो फलानि स्वस्तेभ्यः किसलय कराग्रेण दददा दरिद्रेभ्यो भद्रा श्रियमनिशमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशी अमन्दं सौन्दर्य प्रगरमगरन्दं विकिरति तवास्मिन् मन्दार स्थव सुभगे यादु चरने निमञ्जनम जीवह करचरणश चरणदां अनेरकुम नमस्कारम इन प्रिय शिव हृदय முருகன் பாடல் பாடுபடுகிறேன் பழனியாண்டவர் வருகிறார் தங்க தேரிலே பழனியா

நவதாரம் ஹர ஹரி சிவ சிவ சரவணியாண்டவர் பவனி வருகிறார் தங்க தேரிலே நவபாஷ்

I'm